सचेशश्चोत्पत्तिस्थितिलयकरोऽयं प्रमथको यतो भूतं भव्यं भवति पतिरीशो गणपतिः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। गकारः कण्ठोर्ध्वं गजमुखसमो मर्त्यसदृशो यकारः कण्ठाधो जठरसदृशाकारिति च। अधोभावः कट्यां चरण इति हि सोऽस्य च तमः विभातीत्थं नाम त्रिभुवनसमं भुभुर्भुवसवः। गणाध्यक्षो ज्येष्ठः कपिल अपरो मङ्गलनिधिः दयालुर्हेरम्बो वरद इति चिन्तामणि रजः वरानीशो धूम्रिल्गजवदन नामा शिवसुतो मयूरेशो गौरीतनय इति नामानि पठति। क्षितिस्तोयं वह्निश्वसनैतिखं त्वत्त्रिरुदधिः कुजस्तारः शुक्रो पुरुरुडुबुधो गुत्सधनदो यमः पाशिखाव्य शनिरखिलरूपो गणपतिः। मुखं वह्निः पादौ हरिरसि विधाता प्रजननं रविर्नेत्रे चन्द्रो हृदयमपि कामोऽस्य मदन। करौ शुक्रः कट्यामवनिरुदरं भाति दशनं गणेशस्यासन् वै क्रतुमय वपुषच्चैव सकलम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। सिते भाद्रे मासे प्रतिशरदि मध्याह्नसमये मृदो मूर्तिं कृत्वा गणपतिथौठुण्डी सदृशी समर्चत्युत्साहः प्रभवति महान् सर्वसदने विलोक्यानन्दस्तां प्रभवति नृणां विस्मय इति। गणेशदेवस्य माहात्म्यमेतद्यः श्रावयेद्वापि पठेत् स तस्य क्लेशालयं यान्ति लभेत् स शीघ्रम्। श्रीपुत्रविद्यार्थी गृहं च मुक्तिम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः इति श्रीगणेशमहिम्नस्तोत्रम्।